श्रीहरये नमः। श्रीमद्भागवत महापुराणं द्वितीयस्कन्धः अथ प्रथमोऽध्यायः। श्रीशुक उवाच वरीयानेशते प्रश्नः कृतो लोकहितं नृप आत्मवित्सम्मतः पुंसां श्रोतव्यादिषु यः परः श्रोतव्यादीनि राजेन्द्र नृणां सन्ति सहस्रशः अपश्यतामात्मतत्त्वं गृहेषु गृहमेदिनां निद्रया ह्रियते नक्तं व्यवायेन च वावयः दिवाचार्ते हया राजन् कुटुम्बभरणेन वा देहापत्यकलत्रादिषु आत्मसंज्ञेष्वसत्स्वपि तेषां प्रमत्तो निधनं पश्यन्नपि न पश्यति तस्माद्भारत सर्वात्मा भगवानीश्वरो हरिः श्रोतव्यः कीर्तितव्यश्च स्मर्तव्यश्चेच्छथा भयो एतावान् साङ्ख्ययोगाभ्यां स्वधर्मपरिनिष्ठया जन्मलाभः परः पुंसाम् अन्ते नारायणस्मृतिः प्रायेण मुनयो राजन् निवृत्ता विदिशेदतः नैर्गुण्यस्तारमन्ते स्म गुणानो कथने हरेः इदं भागवतं नाम पुराणं ब्रह्मसंहितम् अधीतवान् द्वापरादौ पितुर्द्वैपायनादहं परिनिष्ठितोऽपि नैर्गुण्य उत्तमश्लोकलीलया गृहीतचेता राजर्षे आख्यानं यदधीतवान् तदहं तेऽभिधास्यामि महापौरुषिको भवान् यस्य श्रद्धततामाशु स्यान्मुकुन्दे मतिः सति एतन्निर्विद्यमानानाम् इच्छतामकुतो भयं योगिनां नृपनिर्णीतं हरेर्नामानुकीर्तनं किं प्रमत्तस्य बहुभिः परोक्षैर्हायणैरिह वरं मुहूर्तं विदितं घटेत श्रेयसे यतः खट्वाङ्गो नाम राजर्षिः ज्ञात्वेयत्तामिहायुषः मुहूर्तात् सर्वमुत्सृज्य गतवानभयं हरिं तवाप्येतर्हि कौरव्य सप्ताहं जीवितावधिः उपकल्पय तत्सर्वं तावद्यत्साम्परायिकम् अन्तकाले तु पुरुष आगते गतसाध्वसः छिन्द्यादसङ्गशस्त्रेण स्पृहां देहेऽनुये च तं गृहात् प्रव्रजितो धीरः पुण्यतीर्थजलाप्लुतः शुचौ विविक्त आसीनो विधिवत्कल्पितासने अभ्यसेन्मनसा शुद्धं त्रिवृद्ब्रह्माक्षरं परं मनो यच्छेज्जितश्वासो ब्रह्मबीजमविस्मरन् नियच्छेद्विषयेभ्योक्षान् मनसा बुद्धिसारथिः मनः कर्मभिराक्षिप्तं शुभार्थे धारयेद्धिया तत्रैकावयवं ध्यायेत् अव्युच्छिन्नेन चेतसा मनो निर्विषयं यक्त्वा ततः किञ्चन न स्मरेत् पदं तत्परमं विष्णोः मनो यत्र प्रसीदति रजस्तमोभ्यामाक्षिप्तं विमूढं मन आत्मनः यच्छेद्धारणया धीरो हन्ति या तत्कृतं मलं यस्यां सन्धार्यमानायां योगिनो भक्तिलक्षणः आशु सम्पद्यते योग आश्रयं भद्रमीक्षतः राजोवाच यथा सन्धार्यते ब्रह्मन् धारणा यत्र सम्मता यादृशी वा हरेदाशु पुरुषस्य मनोमलं श्रीशुक उवाच जितासनो जितश्वासो जितसङ्गो जितेन्द्रियः स्थूले भगवतो रूपे मनः सन्धारयेद्धिया विशेषस्तस्य देहोऽयं स्तविष्टश्च स्तवीयसां यत्रेदं दृश्यते विश्वं भूतं भव्यं भवच्च सत् आण्डकोशे शरीरेऽस्मिन् सप्तावरणसंयुते वैराजः पुरुषो योऽसौ भगवान् धारणाश्रयः पाताళमेतस्य हि पादमूलं पठन्ति पार्ष्णिप्रपदे रसातलं
महातलं विश्वसृजोतगुल्पौ तलातलं वै पुरुषस्य जङ्गे द्वे जानुनी सुतलं विश्वमूर्तेः ऊरुद्वयं वितलं चातलं च महीतलं तज्जगणं महीपते नभस्तलं नाभिसरो गृह्णन्ति उरस्थलं ज्योतिरणीकमस्य ग्रीवामहर्वदनं वै जनोऽस्य तपोरराटीं विदुरादिपुंसः सत्यं तु शीर्षाणि सहस्रशीर्ष्णः इन्द्रादयो बाहव आहुरुस्राः कर्णौ दिशः श्रोत्रममुष्य शब्दः नासत्यदस्रौ परमस्य नासे घ्राणोऽस्य गन्धो मुगमग्निरिद्धः द्यौरक्षिणी चक्षुरभूत्पतङ्गः पक्ष्माणि विष्णोरहणी उभे च तद्भ्रूविजृम्भः परमेष्टिधिष्ण्यम् आपोऽस्य तालु रस एव जिह्वा चन्दांस्यनन्तस्य शिरो गृह्णन्ति दंश्रायमस्नेहकलाद्विजानि हासो जनोन्मादकरी च माया दुरन्तसर्गो यदपाङ्गमोक्षः व्रीडोत्तरोष्ठोधर एव लोभः धर्मस्तनो अधर्मपतोऽस्य पृष्ठं कस्तस्य मेढ्रं वृषणौ च मित्रौ कुक्षिः समुद्रा गिरयोऽस्ति सङ्गाः नद्योऽस्य नाढ्योततनूरुहाणि महीरुहा विश्वतनोर्नृपेन्द्र अनन्तवीर्यश्वसितं मातरिष्व गतिर्वयः कर्म गुणप्रवाहः ईशस्य केशान् विदुरम्बुवाहान् वासस्तु सन्ध्यां कुरुवर्य भूम्नः अव्यक्तमाहुर्हृदयं मनश्च स चन्द्रमाः सर्वविकारकोशः विज्ञानशक्तिं महिमामनन्ति सर्वात्मनोऽन्तःकरणं गिरित्रम् अश्वाश्वतर्युष्ट्रगजानकानि सर्वे मृगा पशवः श्रोणिदेशे वयांसि तद्व्याकरणं विचित्रं मणुर्मणीषा मनुजो निवासः गन्धर्वविद्याधरचारणाप्सरः स्वरस्मृतिरसुरानीकवीर्यः ब्रह्माणनं क्षत्रभुजो महात्मा विढूरुरङ्घ्रि श्रुतकृष्णवर्णः नानाभिधाबीज्य गणोपपन्नो द्रव्यात्मकः कर्म वितानयोगः इयानसावीश्वरविग्रहस्य यः सन्निवेशः कथितो मया ते सन्धार्यतेऽस्मिन् वपुषि स्तविष्टे मनस्वबुद्ध्या न यतोऽस्ति किञ्चित् स सर्वदीवृत्यनुभूत सर्व आत्मा यथा स्वप्नजनेक्षितैकः तं सत्यमानन्दनिधिं भजेत नान्यत्र सज्जेत् यत आत्मपातः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे महापुरुषसंस्थानुवर्णने प्रथमोऽध्यायः। श्रीहरये नमः।